மீனாட்சி சதகத்தில் 20வது ஸ்லோகத்துலேருந்து 25 வரைக்கும் நீங்கள் பார்க்கலாம். त्वत्पाददण्डमबुलप्य ससाससम्भुं सेदो भवशिरमनङ्गदयादिगोव तस्मादकेशवरसुदे जगदीश्वरोऽपि स्थानुत्वमप्युमगदः त्वत्पाणिसौन्दरपराजितपङ्कजानि त्वच्चोनपादयुगले निबदन्ति नित्यमम् अम्रा अभिप्रभुजनेषु स्वदुर्जयेषु दार्यन्दयेव शिरसा सकलैर्जनैस्ते राजज्जबाहुसुमरागनिभप्रभाणि सर्वाणि देवि तव पाणिपदोद्भवानि सर्वाणि दावगणकानि दवोसितानि सौन्दर्यसारकडितानि सुमङ्गलानि माधुर्यवर्यमहिमा बहृदाङ्करङ्क भृङ्गमोल्लरसितः सत्कमलाट्यहस्ते गाम्भीर्यकुम्भिदलसत्हृदये दयास्मिन् दैत्यप्रहारपरशुभ्रवरप्रियः स्यात्। हारो विकारविषयाब्धिजमौक्तिकौघ श्रेणीसहस्रपरिनिष्ठितसारतेजा त्वत्कण्डगच्छिवद एष ममास्तु मात सान्धिप्रदच्छतकोटियुगेषु सिद्धः। त्वन्नासिकापुटविडम्बितभद्ररूपा भद्रे विभाति भगवत्यनुदेन्द्रराहो साष्टीर्जुहोति वदने मदनाग्निहोत्रे लावण्यकल्पितमहोल्लसदाज्यधारां शृङ्गारशान्तिनिलये शिवदेवकान्ते रागानुरञ्जितरते वरसारुवीणे पक्षे सिदप्रदमतो भुवि दृष्टबाल चन्द्रोपमं भुवि भदे त्वयि मोपसेत सङ्गीतशास्त्ररसिके वसपुष्पराग व्यद्धानुवादपरमाङ्गुलिपञ्चकाट्ये बिम्बाधरे फलमसां हृदयः सदार नासामणिप्रमणसम्प्रसंवृदास्ये।